కళ్ళు మూసుకొని చెప్పు ధైర్యంగా. ఓకే దండి రండి. వెళ్ళాలి నేను ఎగ్జామ్ చెప్పారుగా టీచరు. ఇప్పుడు 3వ సారి రాత్రం. ఓకే ఓకే మ్యామ్. లేదండి గోడ. నేను అటు లేదా బయటికి వెళ్ళిపోవా. ఎయిట్ 7430. విసన్నపేట. శ్రీకృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీతా అథ ప్రథమోऽధ్యాయः. అర్జున విషాదయోగः. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవः మామకాః పాండవాశ్చైవ కిమకుర్వత సంజయ. అన్యే చ బహవః శూరాः మదత్తే త్యక్తజీవితాः నానాశస్త్రప్రహర్నాः సర్వే యుద్ధవిశారదాः. అపర్యాప్తం తదస్మాకం బలం భీష్మాభిరక్షితం పర్యాప్తం త్విదమేతేషాం బలం భీమాభిరక్షితం. योत्स्यमानानवेक्षेऽहं ययेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः. यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् క్షేత్ర. సంజయ ఉవాచ ఏవముక్తో హృషీకేశः గుడాకేశేన భారత సేనయోరుభయోర్मध्ये స్థాపయిత్వా రథోత్తమాన్ భీష్మద్రోణప్రముఖతः. सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपद्युश्च शरीरे मे रोमहर्षश्च जायते. गाण्डीवं संस्तते हस्तात् वक्षैव परिदह्यते न च शक्नोम्यवस्थातुं प्रमतीव च मे मनः. ఓం శ్రీ పరమాత్మనే నమః. అథ తృతీయోऽధ్యాయः. కర్మయోగः. అర్జున ఉవాచ జాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ.
नियतं कुरु कर्म त्वं कर्मजायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः यज्ञाद्दान् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर అర్థం కాలేదు మ్యామ్ తస్మాదసక్తः సతతం కార్యం కర్మ సమాచర మేడం కార్యం కర్మ సమాచర అసక్తో హ్యాచరన్ కర్మ పరమాప్నోతి పురుషः कर्मण्यैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि श्रेयान् स्वधर्मो विगुणः परधर्मास्वनुष्ठितात् स्वधर्मे निधनं श्रेय परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वाष्णेय बलादिव नियोजितः ॐ श्री परमात्मने नमः अथ चतुर्थोऽध्यायः ज्ञानयोगः ज्ञानकर्मसन्न्यासयोगः श्रीभगवान् उवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत् जन्म कर्म च मे दिव्यम् एवं वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोध अन्मया मामुपाश्रिताः बहवो ज्ञानतपसा योगो नस्तः परन् वीतरागभयक्रोध अन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगिनं सुखमुत्तमं ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजोःपति दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजोःपति ॐ श्री परमात्मने नमः अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्छ्रेया एतयोरेकं तन्मे ब्रूहि सुनिश्चितम् प्रलपन् विसृजन् गृह्णन् उन्निशन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः
लिप्यते न स पापेन पद्मपत्रमिवाम्बसा అర్థం కాలేదు మేడం. न प्रहृष्ये प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढस् ब्रह्मविद्ब्रह्मणि स्थितः यः हि न प्रहृष्ये प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद्ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते ये स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुक्षैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनोबुद्धि निर्मोक्ष्यपरायणः विगते चाभयक्रोधस् यः सदा मुक्त एव सः ॐ श्री परमात्मने नमः अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवान् उवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तत् शृणु भूमिरापो नलो वायु कं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरस्रदा भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरस्रदा ये चैव सात्विक अपरे अमितस्त्वन्या प्रकृतिज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह अपरे अमितस्त्वन्या प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत् दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते अभ्यासयोगयुक्तेन न मां दुष्कृतिनो मूढा प्रपद्यन्ते न देवताः प्रपद्यन्ते नराधमाः प्रपद्यन्ते नराधमाः माययापहृतज्ञानाः आसुरं भावमाश्रिताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः भजन्ते मां दृढव्रताः
जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः నలభై పేజీ ॐ श्री परमात्मने नमः। अथ अष्टमोऽध्यायः अक्षरपरब्रह्मयोगः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामेवैष्ण्यस्य संशयः अध्यात्मज्ञाननित्यत्वम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्वाधायात्मनः प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति च जन्देहं स याति परमां गतिम् नैते श्रुति पार्थजानन् योगी मुह्यति कश्चन ब्रह्माज्ञाव तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन योगयुक्तो विशुद्धात्मा वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रतिष्ठम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चार्धम् ॐ श्री परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिर्रवाप्यते अव्यक्तं व्यक्तिमापन्नम् अव्यक्ता हि गतिर्दुःखं देहवद्भिर्रवाप्यते एतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते
अभ्यासेऽभ्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अभ्यासेऽभ्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि कुर्वन् सिद्धिमवाप्स्यसि अधैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् मे प्रियो नरः यस्मान्नो विद्यते समशत्रौ च मित्रे च तदा मानापमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः ॐ श्री परमात्मने नमः अथ त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञविभागयोगः श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः इन्द्रियार्थेषु वैराग्यम् इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्ग पुत्रदारगृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु समः सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो सन्न्यासः कर्मयोगश्च समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिम् प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा सर्वगतं सूक्ष्मात् यदादित्यगतं तेज जगद्भासयते किलम् यदा भूतपृथग्भावम् एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा ब्राह्मणो हि प्रतिष्ठातु ॐ श्री परमात्मने नमः अद चतुर्दशोऽध्यायः गुणत्रयविभागयोगः श्रीभगवान् उवाच परं भूयः प्रवक्ष्यामि ज्ञानानाज्ञानमुत्तमं यज्ञात्वा
मुनयः परां सिद्धिमितो गताः सत्त्वं सुखे सञ्जयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजस्सत्त्वं तमश्चैव तमः सत्त्वं रजस्तदा रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी भक्तिमान् मे गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ॐ श्री परमात्मने नमः अथ पञ्चदशोऽध्यायः पुरुषोत्तमप्राप्तियोगः श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पन्नानि यस्थं वेद स वेदवित् न तद्भासयते सूर्य न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांसो जीवलोके जीवभूतः सनातनः मनस्वस्थानीन्द्रियाणि प्रकृतिस्थानि कर्षति यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् यतन्तो प्रकृतात्मानः नैनं पश्यन्त चेतसः यदादित्यगतं तेजः जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तैजो विद्धि मामकम् यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमा अतोऽस्मि लोके वेदेश प्रथितः पुरुषोत्तमः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमा अतोऽस्मि लोके वेदेश प्रथितः पुरुषोत्तमः यदादित्य यो मामेवम सम्मूढ जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत ॐ श्री परमात्मने नमः अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः श्रीभगवानुवाच अभयं सत्त्वसंवृत्तिः ज्ञानयोगव्यवस्थितिः दानं धर्मश्च यज्ञश्च स्वाध्यायस्तपार्जवम् एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः
प्रभवन्त्युग्रकर्माणः एतावदिति निश्चिताः एतां दृष्टिमवस्तभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः यजन्ते नामये मोहात् गृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धा धनमानमदान्विताः मोहात् यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः त्रिविधं नरकस्यैदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम् ॐ श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवान् उवाच कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां वेदमिमं शृणु। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् असत्कृतमवज्ञातम् अनुद्वेगकरं वाक्यं मौन सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। मनःप्रसादसौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते। दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दामसमुदारुतम् तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम्।
అయిపోయింది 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 L4 చెప్పు. పన్నెండో అధ్యాయం తప్పు చెప్పింది చూసావా? నేను చెప్తానే ఉన్నా పన్నెండో అధ్యాయం తప్పు 15 మాత్రం సూపర్. బాగా చెప్పు. 15, 16 అన్ని బాగా చెప్పింది కొన్ని ఎక్కడొక్కడ పోయి 400 పోయింది. ఫస్ట్ మిస్టేకే 4 దాంట్లో వచ్చింది. 400 పోయింది అనుకున్నా. అమ్మ చూడమ్మా. అది ఖర్చు ఏడుపు ఇచ్చింది మీడియం ఏడుపు. ఉందా నోటైందా? హాయ్ బాయ్. మా చెల్లి బాగానే పాడిందిలే, మీరు కంగారు పడద్దు.